शिवाय नमो नमः। गंधम आयु सेंटर लगा दो, उसके बाद तिलक कीजिए। ॐ प्रपञ्च धनवास्तुभ्यो राजो जाम जास्ते हस्वा ईश्वा पराता भगवो वप। ॐ भूर्भुवः स्वाहा श्री साम्ब शिवाय नमो नमः। गन्धं च समर्पयामि। तिलक लगाए। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मोक्षीयमामृता। ॐ श्री साम्ब शिवाय नमो नमः। ॐ तिलकं च समर्पयामि। चावल अक्षतानि च समर्पयामि। ॐ श्री साम्ब शिवाय नमो नमः। पुष्पमाला माला दे दीजिए। ॐ विजयं धनुः परिदिनो विषाद्यो बाणवा उत अनेशानस्याद ईशव आभ्योरस्यान संगतिः। ॐ श्री साम्ब शिवाय नमो नमः। ॐ पुष्पमालां च समर्पयामि। बिल्पत्र। ॐ नमो बिल्वने च कवचने च नमो वर्मणे च वरूथने च नमः शुद्धाय च शुद्धसेनाय च नमो दुन्दुभ्याय पानाय च त्रिगुणं त्रिगुणाकारं त्रिनेत्रं त्रिजनोपापसंहारं बिल्पत्रं शिव अर्पणम्। ॐ श्री साम्ब शिवाय नमो नमः। ॐ बिल्पत्राणि समर्पयामि। ॐ श्री साम्ब शिवाय नमो नमः। धूप धूपं दीपं ग्राहपयामि। ओ जाते हे तीरमीनशमहस्ते बभूव ते धनु तया अस्मन् विश्वता त्वमक्ष्या परिभुज। ॐ श्री साम्ब शिवाय नमो नमः। ॐ धूपं दीपं ग्राहपयामि। नैवेद्यं भोग लगाए। ॐ परीते धर्मनो हे वीर अस्मान् विक्तो विश्वताः अथो जाः ईशनि स्वावारे अस्मन् देहि तव। ॐ श्री साम्ब शिवाय नमो नमः। ॐ नैवेद्यं नैवेद्यामि। श्री ॐ श्री साम्ब शिवाय नमो नमः। ॐ नैवेद्यं नैवेद्यामि। ऋतुफल। ॐ जा फली नीर्या अफला पुष्पा चाश्च पुष्पणिः बृहस्पति प्रसूतास्तानो मुञ्चत्वाहसः। ॐ श्री साम्ब शिवाय नमो नमः। ऋतुफलं च समर्पयामि। तम्बूलं लौंग लची सारी पान का पत्तर। ॐ नमस्त आयुधाताय धृणवे उभ्यामुतते नमो बाहुभ्यां तव धन्वने। ॐ श्री साम्ब शिवाय नमो नमः। ॐ ताम्बूलं च समर्पयामि। ॐ श्री साम्ब शिवाय नमो नमः। दक्षिणां दीजिए। यत् दत्तं यत् परादान यत् पूर्वजास्य दक्षिणः तदगनीर्वैश्य कर्मणा स्वदेवेषु नो ददत। ॐ श्री साम्ब शिवाय नमो नमः। दक्षिणां च समर्पयामि। आरती।